ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं द्वादश स्कन्धः अथ प्रथमोऽध्यायः। राजोवाच स्वधामानुगति कृष्णे यदु वंश विभूषणे कस्य वंशो भवत् पृथिव्या मेतदा चक्ष्वमे मुने। श्रीशुक उवाच योऽन्त्यपुरञ्जयो नाम भाव्यो बार्ह द्रथो नृप तस्या मात्यस्तु शुनको हत्वा स्वामीनमात्मजं प्रद्योत संज्ञं राजानं कर्ता यत् पालकसुतः विशाखायूपस्तत्पुत्रो भवेता राजकस्ततः नन्देवर्धनस्तत्पुत्र पंच प्रद्योतना इमे अष्टत्रिंशोत्तरशतं भोक्ष्यन्ते पृथिवीं नृपाः। शिशुनागस्ततो भाव्य काकवर्णस्तु तत्सुतः क्षेमधर्मा तस्य सूत क्षेत्रज्ञक्षेमधर्मजः विदेशारसुतस्तस्य जातशत्रुर्भविष्यति। दर्भकस्तत्सुतो भावे दर्भकस्याजय स्मृतः नन्दिवर्धन आजेयो महानन्दीसुतस्ततः शिशुनागादशैवैते षष्ट्योत्तरशतत्रयं समाभोक्ष्यन्ते पृथिवीं कुरुश्रेष्ठ कलौ नृपाः। महानन्दीसुतो राजन् शूद्रेगर्भोद्भवो बली महापद्मपति कश्चिन्नन्द क्षत्रविनाशकृत् ततो नृपा भविष्यन्ते शूद्रप्रायास्त्वधार्मिकाः। स एकक्षत्रं पृथिवी मनुल्लङ्घितशासनः शासिष्यति महापद्मो द्वितीय इव भार्गवः। तस्य चाष्टो भविष्यन्ते सुमाल्यप्रमुखा सुताः य इमं भोक्ष्यन्ति महिं राजानस्म शतं समाः। नवनन्दान् द्विज कश्चिद् प्रपन्नानुद्धरिष्यति तेषामभावे जगतिं मौर्या भोक्ष्यन्ति वै खलु। सैव चन्द्रगुप्तं वै द्विजो राज्याभिषेक्ष्यति तत्सुतो वारिसारस्तु ततश्चा शुकवर्धनः। सूयसा भविता तस्य सङ्गतसूयससुतः शालीशुकस्ततस्तस्य सोमशर्मा भविष्यति। शतधन्वा शतस्तस्य भविता तद् बृहद्रथः। मौर्या ह्येते दश नृपा सप्तत्रिंशत्शतोत्तरम् समाभोक्ष्यन्ते पृथिवीं खलु कुरुकुलोद्वः। हत्वा बृहद्रथं मौर्यं तस्य सेनापतिं खलु पुष्यमित्र शुङ्गाह्वा पुष्यमित्रस्तु शुङ्गाह्वा स्वयं राज्यं करिष्यति। अग्निमित्रस्ततस्तस्मात् सुज्येष्ठो भविष्यति। वसुमित्रो भद्रकश्च पुलिन्दो भविता ततः ततो घोषा सुतस्तस्माद् वज्रमित्रो भविष्यति। ततो भागवतस्तस्माद् देवभूतिरिति श्रुतः। शुङ्गा दशैते भोक्ष्यन्ते भूमिं वर्षशताधिकं ततः कण्वानियं भूमिर्यास्यत्यल्पगुणान् नृप। शुङ्गं हत्वा देवभूतिं कण्वो मात्यस्तु कामिनं स्वयं करिष्यति राज्यं वसुदेवो महामतिः। तस्य पुत्रस्तु भूमित्र तस्य नारायणसुतः। नारायणस्य भविता सुशर्मा नाम विश्रुतः। काण्वायना इमे भूमिं चत्वारिंशच्च पंच च शतानि त्रीणि भोक्ष्यन्ते वर्षाणां च कलो युगे। हत्वा काण्वं सुशर्माणं
तद्भृत्यो वृषलो बलि गां भोक्ष्यत्यन्द्रजातीय कञ्चित् कालमसत्तम कृष्णनाथ तद्भ्राता भविता पृथिवीपतिः श्रीशान्तकर्णस्तत्पुत्र पूर्णमासस्तु तत्सुतः लम्बोदरस्तु तत्पुत्रस्तस्माच्चिबिलको नृपः मेघस्वातिशिबिलका दटमानस्तु तस्य च अनिष्टकर्मा ह्यालीय स्थलकास्तस्य चात्मजः तत्पुत्रस्ततु राजा सुनन्दनः च कुरुबभु यत्र शिवस्वातिररिन्दमः तस्यापि गोमति पुत्र पुरीमान् भविता ततः मेदशिरा शिवस्कन्दो यज्ञश्रीस्तत्सुतस्ततः विजयस्तत्सुतो भाव्यश्चन्द्रविज्ञसलु मदिः इते त्रिंशन्नृपतय चत्वार्यब्दशतानि च षट्पञ्चाशत् च पृथिवीं भोक्षन्ति कुरुनन्दन सप्ताधिभिरा आबभृत्या दशगर्दभिनो नृपाः कंका षोडश भूपाला भविष्यन्त्यति लोलुपाः ततोष्टौ यवना भाव्या चतुर्दश तुरुष्कका भूयोदश गुरुण्डास मौना एकादशैव तु एते भोक्षन्ति पृथिवीं दशवर्षशतानि च नवाधिकां च नवतिं मौना एकादशक्षितिं भोक्षन्त्यब्दशतान्यङ्ग त्रीणि तैः संस्थिते ततः किलिकिलायां नृपतयो भूतनन्दूथ बङ्गिरे शिशुनन्देश तद्भ्राता यशोनन्दी प्रवीरकः इत्येते वै वर्षशतं भविष्यन्त्यधिकानि षट् तेषां त्रयोदश सूता भवितारश्च बाल्लिका पुष्पमित्रोऽथ राजन्यो दुमित्रोऽस्य तथैव च एककाला इमे भूपा सप्तान्ध्रा सप्तकोशलाः विदुरः पतयो भाव्या निषदास्तत एव हि मागधानां दो भविता विश्वस्फुर्जि पुरञ्जयः करिष्यत्यपरु वर्णान् पुलिन्दयदुमद्रकान् प्रजाश्च ब्रह्मभूयिष्ठा स्थापयिष्यति दुर्मतिः वीर्यवान् छत्रमुत्साद्य पद्मवत्यां स वै पुरी अनुगङ्गा प्रयागं गुप्तां भोक्षति मेदिनीम् सौराष्ट्रावन्त्याभिराश्च सुरा अर्बुदमालवा भ्रात्याद्विजा भविष्यन्ते शूद्रप्राया जनाधिपाः सिन्धुस्तटं चन्द्रभागां कौन्तीं काश्मीरमण्डलं भोक्षन्ति शूद्रा भ्रात्याद्या म्लेच्छाश्च ब्रह्मवर्चस तुल्यकाला इमे राजन् म्लेच्छप्रायाश्च भूभृतः एते धर्मा नृतपरा फाल्गुधा स्त्रीब्रह्मण्यवः स्त्रीबालगुद्विजघ्नाश्च परदारधनादृताः उदितास्तमितप्राया अल्पसत्त्वाल्पकायुषः असंस्कृता क्रियाहीना रजसा तमसावृताः प्रजास्ते भक्षयिष्यन्ते म्लेच्छा राजन्यरूपिणः तन्नाथास्ते जनपदास्तच्छीलाचारवादिनः अन्योन्यतो राजभिश्च क्षयं यास्यन्ति पीडिताः। इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां द्वादशस्कन्धे प्रथमोत्सवः। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव, अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच श्रीशुक उवाच ततश्चानूदिनं धर्म सत्यं शौचं क्षमा दया कालेन बलिना राजन् नङ्क्ष्यत्यायुर्बलं स्मृतिः वित्तमेव खलु नृणां जन्माचार गुणोदयः धर्मन्यायव्यवस्थायां कारणं बलमेव हि दम्पत्येभिरुचिर्हेतुर्मायैव व्यवहारिके स्त्रीत्वे पुंस्त्वे च हि रतिर्विप्रत्वे सूत्रमेव हि लिङ्गमेवाश्रमाख्याता वन्योन्यापत्तिकारणम् अवृत्त्या न्यायदौर्बल्यं पाण्डित्ये चापलं वचः अनाढ्यते वा साधुत्वे दम्भ एव तु स्वीकार एव चोद्वाहे स्नानमेव प्रसाधनं दूरे वार्ययनं तीर्थं लावण्यं केशधारणम् उदरं भरता स्वार्थ सत्यत्वे धार्ष्ट्यमेव हि दाक्ष्यं कुटुम्बभरणं यशोर्थे धर्मसेवनम् एवं प्रजाभिर्दुष्टाभिराकीर्णे क्षितिमण्डले ब्रह्मवीटे क्षत्रशूद्राणां युबली भविता नृपः प्रजा हि लुब्धैराजन्यैर्निर्घृणैर्दस्यु धर्मवे आच्छिन्नदार द्रवीण यास्यन्ते गिरिकाननं शाकमूला मिषच्छौद्र फलपुष्पाष्टिभोजनाः अनावृष्ट्या विनक्ष्यन्ते दुर्भिक्ष करपीडिताः शीतवा तातपप्रावृड् हिमैरन्योन्यत प्रजाः क्षुत्रिभ्यां व्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तया 320 परमायु कलौ नृणां क्षीयमाणेषु देहेषु देहिनां कलिदोषतः वर्णाश्रमवतां धर्मे नष्टे वेदपथे नृणां पाखण्डप्रचुरे धर्मे दस्यु प्रायेषु राजसु चौर्यान्विता वृथा हिंसा नानावृत्तिषु वै नृषु शूद्रप्रायेषु वर्णेषु छागप्रायासु धेनुषु गृहप्रायेष्वाश्रमेषु यौनप्रायेषु बन्धुषु अणुप्रायासु सधीषु समीप्रायेषु स्थास्नुषु विद्युत्प्रायेषु मेघेषु शून्यप्रायेषु सद्मसु इत्थं खलु गतप्राये जनेतु खरधर्मिणि धर्मत्राणाय सत्त्वेन भगवान् धर्मत्राणाय सत्त्वेन भगवान् अवतरिष्यति चराचर गुरुर्विष्णुरीश्वरस्य हिलात्मनः धर्मत्राणाय साधूनां जन्म कर्मपनुत्तये सम्बलग्राममुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुयशस कल्के प्रादुर्भविष्यति अश्वमासु गमारुह्य देवदत्तं जगत्पतिः असेना साधु दमनमष्टैश्वर्य गुणान्वितः विचरन्ना सुनाक्षोण्यां हयेन प्रतिमद्युतिः
नृपलिङ्गच्छदुदस्युन् कोटिषु निष्यति अथ तेषां भविष्यन्ते मनांसि विशदानि वै वासुदेवाङ्गरागाते पुण्यगन्धा नीलस्पृशां पौरजानपदानां वै हतेष्वखिलदस्युषु तेषां प्रजाविसर्गश्च स्थाविष्ठ सम्भविष्यति वासुदेवे भगवते सत्त्वमूर्तौ हृदि स्थिते यदावतीर्णो भगवान् कल्केर्धर्मपतिर्हरिः कृतं भविष्यति तदा प्रजासुतिश्च सात्विकी यदा चन्द्रस्य सूर्यस्य तथा तिस्य बृहस्पति एकराशौ समेष्यन्ते तदा भवति तत्कृतं ये एतेता वर्तमानाये भविष्यन्ति च पार्थिवा तीत उद्देशत प्रोक्ता वंशीया सोमसूर्ययोः आरभ्य भवतु जन्म यावन्नन्दाभिषेचनम् एतद्वर्षसहस्रं तु शतं पञ्चदशोत्तरं सप्तर्षीणां तु यो पूर्वो दृश्यते उदितौ दिवे तयोस्तु मध्ये नक्षत्रं दृश्यते यद् समं निशि तेनैतारिषयो युक्ता तिष्ठन्त्यब्दशतं नृणां ते त्वदीये द्विजाकाले अधुना चाश्रितमघाः विष्णुर्भगवतो भानु कृष्णाख्योऽसौ देवं गतः तदा विशत कलिर्लोकं पापे यद् रमते जनः यावत् स पादपद्माभ्यां स्पृशन्नास्ति रमापतिः तावद् कलिर्वै पृथिवीं पराक्रान्तो न चासकद् यदा देवर्षय सप्त मघासु विचरन्ति तदा प्रवृत्तस्तु कलिर्द्वादशाब्दशतात्मकः यदा मघाभ्यो यास्यन्ते पूर्वाषाढं महर्षयः तदानन्दात् प्रभृत्येष कलिर्वृद्धिं गमिष्यति यस्मिन् कृष्णो दिवं यातस्तस्मिन्नेव तदा हनि प्रतिपन्नं कलियुगमिति प्राहुः पुराविदा दिव्याब्दानां सहस्रान्ते चतुर्थे तु पुनः कृतं भविष्यते यदा नृणां मनात्मा प्रकाशकम् इत्येष मानवो वंशो यदा संज्ञायते भुवि तथा वीट्ये शूद्रविप्राणां तास्ताज्ञेया युगे युगे एतेषां नामलिङ्गानां पुरुषाणां महात्मनां तथा मात्रा वसिष्ठानां कीर्तिरेव स्थिता भुवि दिवापि सन्तनुर्भ्राता मरुश्चेक्ष्वाकुवंशजा कलापग्रामं आसाते महायोगबलान्वितौ तावेहेत्य कलिरन्ते वासुदेवानुशिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववद् प्रथयिष्यत कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते भूमौ मम त्वं राजन्नेते मया प्रोक्ता नरदेवास्तथा परे भूमौ मम त्वं कृत्वान्ते हे त्वे मां निधनं गताः क्रेमे विड् भस्म संज्ञान्ते राजन्नाम्नोऽपि यस्य च भूतधृक् तत्कृते स्वार्थं किं वेद निरयो यतः कथं सेयमखण्डाभू पूर्वैर्मे पुरुषैर्धृता मत्पुत्रस्य च पौत्रस्य मत्पूर्ववंशजस्य वा तेजोवन्नमयं कायं गृहीत्वात्मा तया बुधाः महिं मम तया चोभौ हित्वान्ते दर्शनं गताः
ये ये भूपतयो राजन् भुञ्जन्ति भुव मोजसा कालेन ते कृता सर्वे कथामात्रा कथासु च इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे द्वितीयोऽध्यायः। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति।